इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य भारत मण्डपे सोल इत्येतस्य सम्मेलनस्य प्रथम संस्करणस्य उद्घाटनं विहितवान्। भारतं वैश्विक शक्ति केन्द्रत्वेन उद्भूतमस्ति इत्यस्मात् कारणात् देशस्य प्रत्येकस्मिन् क्षेत्रे ऊर्जावतां नेतॄणाम् आवश्यकता वर्तते इति प्रधानमन्त्रिणा निगदितम्। भूटानदेशस्य प्रधानमन्त्री दाशो शेरिंग तोब्गे इत्यसौ अद्य अवदत् यत् सोल इति प्रामाणिक नेतॄणां पोषणार्थं प्रधानमन्त्रिणः नरेन्द्र मोदिनः अविचल प्रतिबद्धतायाः अन्यं प्रमाणमस्ति। विदेशमन्त्रालयेन USAID इत्येतस्य वित्तपोषणस्य विषये चिन्ता प्रकटिता। मन्त्रालयस्य प्रवक्ता रणधीर जायसवालः अवदत् यत् सम्बद्धविभागाः अभिकरणानि च अस्मिन् प्रकरणे विचाररतानि सन्तीति। भारतीय जीव विज्ञान कोविदा वन्यजीव संरक्षिका च पूर्णिमा देवी बर्मन इत्येषा टाइम्स पत्रिकया विमेन ऑफ द ईयर इति उपाधिम् अधिगतवती। अपि च विमेन्स प्रीमियर लीग इत्येतस्यां क्रिकेट प्रतिस्पर्धायां रॉयल चैलेंजर्स बेंगलुरु दलस्य प्रतिस्पर्धा मुम्बई इंडियन्स दलेन साकं भविष्यति। अथ वार्ताः विस्तरेण। भारतं वैश्विक शक्ति केन्द्रत्वेन उद्भूतमस्ति इत्यस्मात् कारणात् देशस्य प्रत्येकस्मिन् क्षेत्रे ऊर्जावतां नेतॄणाम् आवश्यकता वर्तते इति प्रधानमन्त्रिणा नरेन्द्र मोदिना सबलतया प्रोदीरितम्। अद्य नवदिल्ल्याः भारत मण्डपे स्कूल ऑफ अल्टिमेट लीडरशिप सोल इत्येतस्य सम्मेलनस्य प्रथम संस्करणस्य उद्घाटनानन्तरं सम्बोधयन् श्रीमोदी अवदत् यत् देशे एतादृशानां विश्वस्तरीय नेतॄणाम् आवश्यकता वर्तते ये प्रवृत्तिं निर्धारयितुं कठिनतायाः समाधानानि च अन्वेष्टुं शक्नुवन्ति। नेशन बिल्डिंग के लिए व्यक्ति निर्माण से राष्ट्र निर्माण, जन से जगत, जन से जग, ये किसी भी ऊंचाई को प्राप्त करना है, विशालता को पाना है तो आरंभ जन से ही शुरू होता है। अत्रावधौ जनसमागमं सम्बोधयन् प्रधानमन्त्री विश्वस्तरीयस्य नेतृत्वस्य निर्माणे सोल इत्येतस्य महत्त्वम् उद्घाटितवान्। श्रीमोदी अवदत् यत् राष्ट्रस्य विकासे मानव संसाधनं प्रमुखां भूमिकां निभालयतीति। स्वामी विवेकानंद जी भारत को गुलामी से बाहर निकालकर भारत को ट्रांसफॉर्म करना चाहते थे और उनका विश्वास था कि अगर 100 लीडर्स उनके पास हो तो वो भारत को आजादी नहीं बल्कि दुनिया का नंबर 1 देश बना सकते हैं। वैश्विकोत्तमाभ्यासैः सह सम्पर्कं साधयित्वा विश्वस्तरीय शासनस्य तथा च नीतिनिर्माण पर्यावरण व्यवस्थायाः निर्माणार्थम् आवश्यक पदक्षेपाः उत्थापनीयाः इति प्रधानमन्त्री कथितवान्। असौ इत्यपि अवदत् यत् स्कूल ऑफ अल्टिमेट लीडरशिप इत्येतस्य स्थापना विकसित भारतस्य यात्रां प्रति महत्वपूर्णं सोपानमिति वर्तते। अस्मिन् अवसरे भूटानदेशीयः प्रधानमन्त्री दाशो शेरिंग तोब्गे इत्यसौ अवदत् यत् सोल इति प्रामाणिक नेतॄणां पोषणार्थं प्रधानमन्त्रिणः नरेन्द्र मोदिनः अविचल प्रतिबद्धतायाः अन्यं प्रमाणमस्ति। असौ अवदत् यत् भारतं विकसित भारतं भवितुं सज्जमस्ति। 2 दिवसात्मकं सोल इति सम्मेलनं एकं प्रमुखं मञ्चरूपेण कार्यं करिष्यति यत्र राजनीतिः, क्रीडाः, कलाः, प्रसारमाध्यमाः, आध्यात्मिक जगतः, सार्वजनिक नीतिः, व्यवसाय, सामाजिक क्षेत्र इत्यादीनां विविध क्षेत्राणां नेतारः स्वस्य प्रेरक जीवन यात्रां विनिमयीकरिष्यन्ति। दि स्कूल ऑफ अल्टिमेट लीडरशिप इतीदं गुजरात राज्ये आगामिनी नेतृत्व संस्था अस्ति या प्रामाणिक नेतृभ्यः सार्वजनिक कल्याणं प्रवर्तयितुं समर्थं कर्तुं च परिकल्पिता अस्ति। केन्द्रीय स्वास्थ्य मन्त्री जेपी नड्डाः अभिव्यक्तवान् यत् विगतेषु 10 वर्षेषु स्वास्थ्ये सम्भूयमाने व्यये 64% अल्पता आगतास्ति। साम्प्रतं यावत् 39% यावत् अस्ति।
अद्य नवदिल्ल्यां 25,200 अन्ताराष्ट्रिय स्वास्थ्य संवादस्य 12 संस्करणं सम्बोधयन् श्री नड्डा प्रावोचत् यत् प्रधानमन्त्री जनारोग्य योजनायाः राष्ट्रिय स्वास्थ्य अभियानस्य अन्यासां च योजनानाम् अन्तर्गतं प्रदीयमानाभिः सेवाभिः सह स्वास्थ्ये गम्यमाने व्यये अल्पता समंकिता। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। 3 दिवसात्मकं दिल्ली विधानसभा सत्रं सोमवासरात् समारप्स्यते। वार्ताहरान् सूचयन् भाजपेति दलीयः नेतारः विजेन्द्रगुप्ताः कथितवान् यत् दिल्ली मन्त्रिमण्डलेन फरवरी मासे 24, 25, 27 दिनाङ्केषु 3 दिवसात्मकस्यास्य विधानसभा सत्रस्य आयोजनाय निर्णयोऽयं निर्णीतः। असौ अवदत् अध्यक्षा उपाध्यक्षयोः निर्वाचनानन्तरं सत्रस्य प्रथमा कार्यसूची CAG इति प्रतिवेदनस्य प्रस्तुतीकरणमिति विद्यते। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याः विज्ञानभवने अखिल भारतीय मराठी साहित्य सम्मेलनं 98तमं समुद्घाटितवान्। 3 दिवसात्मके एतस्मिन् सम्मेलने सांस्कृतिक प्रदर्शनेन सह प्रख्यात साहित्यकारैः सह संवादसत्रम् आयोजयिष्यते। सम्प्रति श्रूयन्तां महाकुम्भ सम्बद्धाः वार्ताः। प्रयागराजे महाकुम्भे भक्ति आस्था आध्यात्मिकताभिः साकं शिक्षायाम् अपि सविशेषं बलं दीयते। उत्तरप्रदेश सर्वकारस्य उपक्रमस्य अन्तर्गतं मेलाक्षेत्रस्य प्रत्येकमपि सेक्टर इति उपक्षेत्रेषु विद्याकुम्भ नामकाः विद्यालयाः स्थापिताः सन्ति। अस्माकं श्रोतांसि सूचयन्ति यत् तत्र 5मी कक्षापर्यन्तं छात्रेभ्यः निःशुल्कं शिक्षया सममेव अन्याः सुविधाः अपि प्रदीयमानाः सन्ति। ध्येयमस्ति यत् देशस्य विभिन्न भागेभ्यः महाकुम्भे कार्यं कर्तुम् आगताः श्रमिक बालकाः अत्र विद्याकुम्भ विद्यालयेषु पठन्ति। एतेषां सचल विद्यालयानां माध्यमेन महाकुम्भस्य अवसरेऽपि बालकानां शैक्षिकी प्रगतिः विनैव व्यवधानं यथावस्थमेव प्रचलति। अत्रेदं ध्यातव्यं यत् स्यूतं गणपरिधानं पादत्राणं च अतिरिच्य सर्वाणि आवश्यकानि अध्ययन वस्तूनि छात्रेभ्यः निःशुल्कं वितीर्यन्ते। एतेषां विद्यालयानां छात्राणां कृते तत्र स्मार्ट क्लास इति कुशलकक्षाः अपि कल्पिताः सन्ति। यद्यपि भूरिजनानां कृते एकः नूतनः अनुभवः वर्तते। संस्कृतवार्ता कक्षतः युवराज भट्टराई। भारतीय जीव विज्ञान कोविदा वन्य जीव संरक्षिका च पूर्णिमा देवी बर्मन इत्येषा टाइम पत्रिकया विमेन ऑफ द ईयर इति उपाधिम् अधिगतवती। अयं पुरस्कारः विविधेषु क्षेत्रेषु अद्वितीय कार्येभ्यः प्रदीयते। 45 वर्षीया पूर्णिमा देवी अस्यां सूच्याम् एकमात्रमेव भारतीया महिलास्ति। असम प्रदेश वास्तव्या पूर्णिमा देवी लुप्तप्राय स्थानीयस्य हरगिला पक्षिणः रक्षायां सोत्कृष्ट प्रयासेभ्यः ज्ञायते। जम्मू कश्मीर राज्ये द्विपक्षीयं यातायातं प्रबन्धितमस्ति। बनिहालस्य रामसू इत्यस्य च मध्ये निरन्तरं जायमानस्य हिमपातस्य कारणेन अस्थायिरूपेण अवरुद्धः NH-44 इत्याख्यः जम्मू श्रीनगर राष्ट्रिय राजमार्गः पुनः प्रवर्तितः। आकाशवाण्याः जम्मू वार्ताहरेण सूचितं यत् यात्रिवाहनानि सम्प्रति उभयपक्षतः चलन्ति सन्ति। यातायातारक्षिबलेन प्रतिपादितं यत् भारवाही वाहनानाम् अपि गमनागमनं शीघ्रमेव अनुमन्स्यते। यात्रिणां सुरक्षित यात्रायै मार्गपङ्क्तेरनुशासनस्य पालनार्थं परामर्शः प्रदत्तः अस्ति। इतः पूर्वं राष्ट्रिय राजमार्गः ह्यः चीरसायं वाहनानां यातायातार्थं पिहितम् आसीत्। क्रिकेट वार्तायां विमेन्स प्रीमियर लीग इत्येतस्यां क्रिकेट प्रतिस्पर्धायां रॉयल चैलेंजर्स बेंगलुरू दलस्य प्रतिस्पर्धा मुम्बई इंडियन्स दलेन साकमेव अद्य सायंकाले बेंगलुरू नगरस्य M चिन्नास्वामी क्रीडाङ्गणे सुनिश्चिता अस्ति। इति वार्ताः।